प्रथमं तु महादेवं द्वितीयं तु महेश्वरं तृतीयं शंकरं प्रोक्तं चतुर्थं वृषभध्वजं पंचमं कृत्तिवासं च षष्ठं कामांगनाशनं सप्तमं देवदेवेशं श्रीकंठं चाष्टमं तथा नवमं तुहरं देवं दशमं पार्वतीपतिं रुद्रमेकादशं प्रोक्तं द्वादशं शिवमुच्यते एतद्द्वादशनामानि त्रिसंध्यं यः पठेन्नरः गोघ्नश्चैव कृतघ्नश्च भ्रूणः गुरुतल्पगः स्त्रीबालघातकश्चैव सुरापो वृषलीपतिः सर्वं नाशयति पापं शिवलोकं स गच्छति शुद्धस्फटिकसङ्काशं त्रिनेत्रं चन्द्रशेखरम् इन्दुमण्डलमध्यस्थं वन्दे देवं सदाशिवम् इति श्रीरुद्रद्वादशनामस्तोत्रं संपूर्णम् ॐ